सर्वेभ्यः नमो नमः। बहुदिनात् परं वयं मिलामः। अद्य वयं तृतीयः पाठस्य किञ्चित् अभ्यासं कुर्मः। तृतीयः पाठे अस्ति संख्यावाची शब्दाः। अत्र संख्यां वदामः चेत् लिङ्गत्रयं वर्तते संख्यायां। पुंलिंग, स्त्रीलिंग, क्लीबलिंग इत्युक्ते नपुंसकलिंग। चत्वारि पर्यन्तं लिंगस्य भेदः अस्ति। यथा पुंलिंगे एकं वदामः चेत् अत्र एकः आगच्छति, द्वौ, त्रयः, चत्वारः। पुंलिंगे भवति एकः, द्वौ, त्रयः, चत्वारः। स्त्रीलिंगे भवति एका, द्वे, तिस्रः, पुनः चतस्रः। पुनः क्लीबलिंग इत्युक्ते नपुंसकलिंगे भवति एकं, द्वे, त्रीणि, चत्वारि। एवं लिंगस्य विभेदः अस्ति। चत्वारि पर्यन्तं संख्यायाः भेदः अस्ति। पुंलिंगे भवति एकः, द्वौ, त्रयः, चत्वारः। स्त्रीलिंगे भवति एका, द्वे, तिस्रः, चतस्रः। पुनः नपुंसकलिंगे भवति एकं, द्वे, त्रीणि, चत्वारि। यथा वयम् उदाहरणं वदामः चेत् एकः यदि वदामः तर्हि पुंलिंगे किं भवति? किञ्चित् मार्जनं कुर्मः। यदि बालकः इति शब्दं भवति, बालकः, तो पुंलिंग शब्द बालकः। अत्र किं भवति? एकः, एकः बालकः, द्वौ बालकौ, त्रयः बालकाः, चत्वारः बालकाः। एवं भवति एकः बालकः, द्वौ बालकौ, त्रयः बालकाः, चत्वारः बालकाः। एवं एकवचनं, द्विवचनं, पुनः बहुवचनं। पुनः स्त्रीलिंगे किं भवति? स्त्रीलिंगे भवति स्त्रीलिंगे एका बालिका, द्वे बालिके, त्रीणि, क्षम्यतां, तिस्रः बालिकाः, पुनः चतस्रः बालिकाः। एवं भवति एका बालिका, द्वे बालिके, तिस्रः बालिकाः, चतस्रः बालिकाः। एवं स्त्रीलिंगे चत्वारि पर्यन्तं भवति लिंगस्य भेदः।
पुनः अस्ति क्लीबलिङ्ग नपुंसकलिङ्ग अत्र पर्यन्तम् आगच्छति। तो नपुंसकलिङ्गे किं भवति एकं पुस्तकं मकारस्य स्थानम् अत्र एकं पुस्तकं द्वे पुस्तके त्रीणि पुस्तकानि एवं भवति। पुनः चत्वारि पुस्तकानि चत्वारि पुस्तकानि एवं लिङ्गस्य भेदाः सन्ति। तो किं भवति पुंलिङ्गे एकः द्वौ त्रयः चत्वारः स्त्रीलिङ्गे एक द्वे तिस्रः चतस्रः क्लीबलिङ्गे अर्थात् नपुंसकलिङ्गे एकं द्वे त्रीणि चत्वारि। इदानीम् अत्र यः कोऽपि शब्दरूपम् आगच्छतु पुंलिङ्गस्य ये शब्दाः सन्ति अत्र भवति। यथा वेदः वेदः पुंलिङ्गशब्दः अत्र किं भवति एकः वेदः एका वेदा कदापि न भवति एकं वेदं कदापि न भवति। किमर्थं वेदः शब्दमस्ति पुंलिङ्गम् अतः एकः वेदः द्वौ वेदौ त्रयः वेदाः चत्वारः वेदाः बहुवचनं। पुनः स्त्रीलिङ्गः अस्ति बालिका इति स्थाने वयं यदि पश्यामः गायिका तत्र गायिका शब्दं किम् अस्ति स्त्रीलिङ्ग अतः एका गायिका द्वे गायिके तिस्रः गायिकाः चतस्रः गायिकाः। पुनः नपुंसकलिङ्गे नपुंसकलिङ्गस्य शब्दाः सन्ति पुष्पं नेत्रं फलम् एवं गृहं व्यजनं वातायनं द्वारम् एवं भवति। तो अत्र नपुंसकलिङ्गे भवति एकं पुष्पं द्वे पुष्पे त्रीणि पुष्पाणि चत्वारि पुष्पाणि एवं भवति। अत्र पर्यन्तं लिङ्गस्य भेदः अस्ति। अनन्तरं प्रायः समानाः वर्तन्ते लिङ्गाः। यथा पुंलिङ्गे किं भवति पुंलिङ्ग स्त्रीलिङ्ग पुनः क्लीबलिङ्ग चतुर्थपर्यन्तं भेदाः सन्ति। पुनः पञ्चमतः संख्या पञ्चमतः समानं भवति। यथा पञ्च बालकाः पञ्च बालकाः पञ्च बालिकाः पञ्च पुस्तकम् एवं समानमस्ति पञ्च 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 केवलम् अत्र बालकाः पुंलिङ्ग बहुवचने बालिकाः स्त्रीलिङ्ग बहुवचने पुनः पुस्तकं पुस्तकानि भवति। क्षम्यताम् अत्र बहुवचनं पुस्तक शब्दस्य बहुवचनं भवति पुस्तकानि पुस्तकानि एवं भवति। यथा बालक शब्दस्य एकवचनमस्ति बालकः द्विवचनं बालको बहुवचनं बालकः। तथैव बालिका शब्दस्य एकवचनमस्ति बालिका द्विवचनमस्ति बालिके बहुवचनमस्ति बालिकाः। पुनः पुस्तकं शब्दस्य एकवचनम् अस्ति पुस्तकं द्विवचनमस्ति पुस्तके बहुवचनमस्ति पुस्तकानि एवं किन्तु संख्या समानं भवति पञ्च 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 चत्वारि अनन्तरं समानं सर्वत्र लिङ्गस्य भेदः नास्ति। यथा पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः एवं त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः अशीतिः नवति शतम् एवं शतं पर्यन्तं संख्या सन्ति। भवन्तः गृहे अभ्यासं कुर्वन्तः पूर्वं प्राप्तवन्तः पूर्वस्मिन् कक्षायां द्वितीय तृतीय कक्षायां संख्यायाः ज्ञानं प्राप्तवन्तः। इदानीं यथा वेदाः कति वेदाः सन्ति चत्वारः वेदाः सन्ति।
वेदाः चत्वारः सन्ति तत्र वेद पुंलिङ्ग शब्द बहुवचनं चत्वारः वेदाः सन्ति। पुनः विद्यालये यदि वयं पृच्छामः कति छात्राः सन्ति तर्हि प्रकोष्ठे पृच्छामः चेत् कति छात्राः सन्ति चिन्तयन्तु 30 छात्राः सन्ति तत्र 30 एव भवन्ति। केवलं लिङ्गस्य भेदः अस्ति 1 2 3 4 1 2 3 4 1 2 3 4 अत्र पर्यन्तं लिङ्गस्य भेदः अस्ति। पुनः पुराणवाचक शब्द यथा तृतीयः पाठः पुंलिङ्गे तथा भवति प्रथमः पाठः द्वितीयः पाठः तृतीयः पाठः चतुर्थः पाठः तथा। पुनः क्लीवलिङ्गे एका बालिका द्वे बालिके तिस्रः बालिकाः एवं भवति। तो लिङ्गस्य भेदः अत्र पर्यन्तम् अत्र पुस्तके दत्तमस्ति। रिक्तस्थानम् अभ्यासं पश्यामः। एकम् अस्ति तत्र मम विद्यालयः ब्रेकेट मध्ये अस्ति एक इति शब्दः। तो विद्यालयः कः लिङ्गः विद्यालय शब्द पुंलिङ्गः अतः किं भवति एक शब्दं किं भवति एकः इति भवति। अत्र रिक्तस्थाने किं भवति मम विद्यालयः एकः आदर्शः विद्यालयः। अनन्तरम् अस्ति अस्मिन् विद्यालये डैश प्रमुखं प्रवेशद्वारम् अस्ति इत्युक्ते तत्र लिङ्गस्य भेदः अस्ति। अत्र द्वारं नपुंसकलिङ्ग अतः अत्र किं भवति अस्मिन् विद्यालये एकं प्रमुखं द्वारम् अस्ति। एकं प्रमुखं द्वारं नपुंसकलिङ्गम् अस्ति अतः एकम् अस्ति तत्र एकं भवति। अन्यत्र अस्ति सहायकानि द्वाराणि सन्ति द्वारं द्वारे द्वाराणि बहुवचने द्वाराणि सन्ति। कति सन्ति अत्र संख्या फुलम् अस्ति पुस्तके। अत्र किम् अस्ति क्रमसंख्या अत्र 3 भवितव्यम् आसीत् ह्रस्व इति लिखितमस्ति किन्तु फुलम् अस्ति अत्र 3 संख्या 3 एवम् अस्ति। तो किं भवति 3 सहायकानि द्वाराणि सन्ति। पुनः अस्ति अत्र डैश विज्ञान प्रयोगशालाः सन्ति। विज्ञान प्रयोगशाला प्रयोगशाला स्त्रीलिङ्ग बालिका शब्दवत् अतः अत्र किं भवति चतुर्शब्द 4 शब्द तत्र स्त्रीलिङ्गे भवति। अत्र चतस्रः विज्ञान प्रयोगशालाः सन्ति चतस्रः भवन्ति। किमर्थं विज्ञान प्रयोगशाला स्त्रीलिङ्ग शब्द अतः तत्र स्त्रीलिङ्ग संख्या भवति चतस्रः। अनन्तरं प्रधान आचार्यस्य डैश सहायको उपप्रधान आचार्यौ स्त इत्युक्ते आचार्यः शब्दमस्ति पुंलिङ्ग अतः अत्र किमस्ति संख्या 2 अस्ति। अत्र पुंलिङ्गे किम् आसीत् 2 1 2 3 4 एवम् आसीत् 2 संख्या अतः किं भवति प्रधानाचार्यस्य 2 सहायको उपप्रधानाचार्यौ स्तः एवं रिक्तस्थानमस्ति। अनन्तरम् अस्ति क्रमाङ्क 2 अत्र क इति क्रम संख्या अस्ति। अस्मिन् उपवने 20 संख्या लिखितमस्ति। आम्रवृक्षाः सन्ति अङ्कमध्ये अस्ति वयम् अक्षरेण लिखितव्यम् अस्माकं किं भवति अत्र अस्मिन् उपवने 20 आम्रवृक्षाः सन्ति अत्र 20 इति लिखितव्यम्। अनन्तरम् उद्याने 50 अशोकवृक्षाः सन्ति। किं संख्या 50 उद्याने 50 अशोकवृक्षाः सन्ति। वाटिकायां 40 विकसितानि पुनः अर्धविकसितानि कुसुमानि सन्ति। कति अत्र 3 इति भवितव्यमस्ति 35 अस्ति इत्युक्ते देवनागरी अङ्कमध्ये एवं भवति। तो वाटिकायां 40 विकसितानि 35 च अर्धविकसितानि कुसुमानि सन्ति 35 इति वक्तव्यं लिखितव्यं तत्र। पुनः अस्ति वाटिकायां
चतुर्पञ्चाशत् गन्धकुसुमानि सन्ति। चतुर्पञ्चाशत् इति लिखितव्यं। पुनः उद्याने पञ्चविंशतिः निम्बवृक्षाः सन्ति। कति सन्ति? उद्याने 25 निम्बवृक्षाः सन्ति। एवम् अभ्यासः। अनन्तरं क्रमाङ्क 3 अत्र अस्ति वेदः। पूर्वम् उक्तवान् वेदाः कति सन्ति? वेदाः 4 सन्ति। किं लिखितव्यम् अत्र? 4 पुंलिङ्गशब्द वेदः। अतः पुराणानि कति सन्ति? पुराणानि 18 सन्ति। 18 पुराणानि सन्ति। एवं रामायणे कति काण्डाः सन्ति? रामायणे 7 काण्डाः सन्ति। कति काण्डाः सन्ति? रामायणे कति काण्डाः वर्तन्ते? 7 काण्डाः। एवं 7 लिखितव्यम्। भासस्य कति नाटकानि सन्ति? भासस्य 13 नाटकानि सन्ति। कति नाटकानि? 13 नाटकानि सन्ति। पाण्डवाः कति पाण्डवाः सन्ति? 5 पाण्डवाः सन्ति। कति पाण्डवाः सन्ति? 5। अनन्तरं क्रमाङ्क 4 अत्र अस्ति संख्यावाचक शब्दैः रिक्तस्थानानि पूरयत। अत्र अस्ति वर्षे मासाः भवन्ति। कति मासाः भवन्ति वर्षे? सर्वे जानीमः वर्षे 12 मासाः भवन्ति। पुनः मासे दिनानि भवन्ति। कति दिनानि भवन्ति मासे? मासे 30 दिनानि भवन्ति। सर्वे जानन्ति मासे 30 दिनानि भवन्ति। पुनः सप्ताहे 10 दिनानि भवन्ति। सप्ताहे कति दिनानि? सप्ताहे 7 दिनानि भवन्ति। कति दिनानि? 7 दिनानि। एवं दिने 10 होराः भवन्ति। कति होराः? होराः इत्युक्ते घण्टा। दिने 14 होराः भवन्ति। 14 इत्युक्ते 24। 14 होराः भवन्ति। मासे पक्षौ स्तः। पक्षौ इत्युक्ते 2 पक्षौ स्तः। पक्षः पुंलिङ्गशब्द अतः पक्षौ। अतः अत्र 2 पुंलिङ्ग लिखितव्यं। तो मासे 2 पक्षौ स्तः। एवं 5 क्रमाङ्क अधलिखित वाक्येषु अंकानां स्थाने संख्यावाचकैः शब्दैः रिक्तस्थानपूर्तिः क्रियताम्। एवं लिखितमस्ति। पुनः पश्यन्तु अत्र एकेन छात्रेण वार्षिकपरीक्षायां संस्कृते 80 संख्याः अंकाः प्राप्तवन्तः। कति अंकाः? एकेन छात्रेण वार्षिकपरीक्षायां संस्कृते 80 अंकाः, गणिते 75 अंकाः, विज्ञाने 60 अंकाः, आङ्ग्लभाषायां 70 अंकाः, हिंदी भाषायां च 65 अंकाः लब्धाः। तेन संस्कृते सर्वाधिकाः अंकाः प्राप्ताः। केन प्राप्ताः? एकेन छात्रेण संस्कृते अधिकाः अंकाः प्राप्ताः। कति अंकाः? 80 अंकाः प्राप्ताः। नमो नमः। अद्यपर्यन्तं वयं ये संख्या ज्ञानं ज्ञातवन्तः। कस्यापि सन्देहः अस्ति चेत् दूरवाणी संख्या सर्वेषां हस्ते प्रायः अस्ति। दूरवाणी कृत्वापि मां प्रष्टुं शक्यते व्यक्तिगतरूपेण। नमो नमः। पुनः मिलामः। धन्यवादः।